अङ्गं हरेः पुलकभूषणमाश्रयन्ती भृङ्गाङ्गनेव मुकुलाभरणं तमालम् अङ्गीकृता अखिलविभूतिरपाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवतायाः मुग्धा मुहुर्विदधति वदने मुरारेः प्रेमात्रपाप्रणिहितानि गता गतानि मालादृशोर्मधुकरीव सा मे श्रियं दिशतु सागरसम्भवायाः विश्वामरेन्द्रपद विभ्रमदानदक्षा मानन्दहेतुरधिकं मुरुविद्विषोऽपि ईषन्निषीदतु मै क्षणमिक्षणार्ध मिन्दिवरोदर सहोदरमिन्दिरायाः आमीलिताक्षमधिगम्य मुदा मुकुन्द मानन्दकन्दमनिमेषमनङ्गतन्त्रम् आके करस्थितकनिकपक्ष्मनेत्रं भुत्यै भवेन्मम भुजङ्गशयाङ्गनायाः भावन्तरे मधुजितः श्रितकौस्तुभेयाः विभाति कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमावहतो मे कमलालयायाः कालाम्बुदालि ललितो धाराधरे स्फुरति या मातुः समस्त जगतां महनीय भद्राणि मे दिशतु भार्गवनन्दनायाः प्राप्तं पदं प्रथमतः किलि यत्प्रभावान् माङ्गल्यभाजिमधुमाथिनि मन्मथेन मय्यापतेत्तदिह मन्थरमिक्षणार्धं मन्दालसञ्चमकरालय कन्यकायाः दद्यादुदयानुपवनोद्रविणाम्बुधारामस्मिन्न किञ्चन विहङ्गशिशौ विशन्ने चिराय दूरं नारायणप्रणयिनी नयनाम्बुवाहः इष्टाविशिष्टमतयोऽपि यया दयार्द्र दृष्ट्या त्रिविष्टपपदं सुलभं लभन्ते दृष्टिः प्रविष्टकमलोदरदीप्तिरिष्टाम् पुष्टिं कृसिष्ठमम पुष्करविष्टरायाः गिर्देवतेति गरुडध्वजसुन्दरीति शाकम्भरीति शशिशेखरवल्लभेति संस्थितायै तस्यै नमः स्त्रिभुवनैकगुरोष्टरुन्यै श्रुत्यै नमोस्तु शुभकर्मफलप्रसुत्यै रत्यै नमोस्तु रमणीयगुणार्डवायै शक्त्यै नमोस्तु शतपत्रनिकेतनायै पुष्ट्यै नमोस्तु पुरुषोत्तमवल्लभायै नमोऽस्तु नालीकनिभाननायै नमोऽस्तु दुग्धोदधिजन्मभुत्यै नमोऽस्तु सोमामृतसोदरायै नमोस्तु नमोस्त सो नमोस्त नारायणवल्लभायै सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदानविभवानि सरोरुहाक्षि त्वद्वन्दनानि दुरिताहरणोद्यतानि मामेव मातर्णिशं कलयन्तु नान्यत् यत्कटाक्षसमुपासनाविधिः सेवकस्य सकलार्थसम्पदः सन्तनोतिवचनाङ्गमान् सैष्ठां मुरारिहृदयेश्वरीं भजे सरसिजिनिलये सरोजहस्ते धवलतरांशुकगन्धमाल्यशोभे भगवति हरिवल्लभे मनोज्ञेते भुवनभूतिकरी प्रसीद मह्यम् दिग्धस्थिभिः कनककुम्भमुखावशिष्टस्वर्वाहिनी विमलचारुजल प्रातर्नमामि जगतां जननीम शेष लोकाधिनाथ गृहिणीमृताब्धिपुत्रीम् कमले कमलाक्षवल्लभे त्वं करुणापूरतरङ्गितैरपाङ्गैः अवलोकय माम किञ्चनाम् प्रथमम् पात्रम् कृत्रिमम् दयायाः स्तुवन्ति ये स्तुतिभिर्मुभिर्वहं त्रयीं मयि त्रिभुवन् मातरं रमाम् गुणाधिका गुरुतरभाग्यभागिनो भवन्ति ते भुवि बुध जय मा महालक्ष्मि अङ्गं हरेः पुलकभूषणमाश्रयन्ती भृङ्गाङ्गनेव मुकुलाभरणं तमालम् अङ्गीकृता अखिलविभूतिरपाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवतायाः मुग्धा मुहुर्विदधति वदने मुरारेः प्रेमात्रपाप्रणिहितानि गता गतानि मालादृशोर्मधुकरीव सा मे श्रियं दिशतु सागरसम्भवायाः विश्वामरेन्द्रपद विभ्रमदानदक्षा मानन्दहेतुरधिकं मुरुविद्विषोऽपि ईषन्निषीदतु मै क्षणमीक्षणार्ध मिन्दिवरोदर सहोदरमिन्दिरायाः आमीलिताक्षमधिगम्य मुदा मुकुन्द मानन्दकन्दमनिमेषमनङ्गतन्त्रम् आके करस्थितकनिकपक्ष्मनेत्रं भुत्यै भवेन्मम भुजङ्गशयाङ्गनायाः भावन्तरे मधुजितः श्रितकौस्तुभेयाः रावलीव हरिनीलमयि विभाति कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमावहतु मे कमलालयाः कालाम्बुदालिलितो रचिकैटभारिर् धाराधरे स्फुरति यातडिदङ्गने वा मातुः समस्त जगतां महनीय मे दिशतु भार्गवनन्दनायाः प्राप्तं पदं प्रथमतः किलि यत्प्रभावान् माङ्गल्यभाजि मधुमाथिनि मन्मथेन मय्यापतेत्तदिह मन्थरमिक्षणार्धम् मन्दालसञ्चमकरालय कन्यकायाः दद्यादुदयानुपवनोद्रविणाम्बुधारामस्मिन्न किञ्चन विहङ्गशिशौ विशन्ने चिराय दूरं नारायणप्रणयिनी नयनाम्बुवाहः इष्टाविशिष्टमतयोऽपि यया दयार्द्र दृष्ट्या त्रिविष्टपपदं सुलभं लभन्ते दृष्टिः प्रविष्टकमलोदरदीप्तिरिष्टाम् पुष्टिं कृसिष्ठमम पुष्करविष्टरायाः गिर्देवतेति गरुडध्वजसुन्दरीति शाकम्भरीति शशिशेखरवल्लभेति संस्थितायै तस्यै नमः स्त्रिभुवनैकगुरोष्टरुन्यै श्रुत्यै नमोस्तु शुभकर्मफलप्रसुत्यै रत्यै नमोस्तु रमणीयगुणार्डवायै शक्त्यै नमोस्तु शतपत्रनिकेतनायै पुष्ट्यै नमोस्तु पुरुषोत्तमवल्लभायै नमोऽस्तु नालीकनिभाननायै नमोऽस्तु दुग्धोदधिजन्मभुत्यै नमोऽस्तु सोमामृतसोदरायै नमोस्तु नारायणवल्लभायै सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदानविभवानि सरोरुहाक्षि त्वद्वन्दनानि दुरिताहरणोद्यतानि मामेव मातर्णिशं कलयन्तु नान्यत् यत्कटाक्षसमुपासनाविधिः सेवकस्य सकलार्थसम्पदः सन्तनोतिवचनाङ्गमान् सैष्ठां मुरारिहृदयेश्वरीं भजे सरसिजिनिलये सरोजहस्ते धवलतरांशुकगन्धमाल्यशोभे भगवति हरिवल्लभे मनोज्ञेते भुवनभूतिकरी प्रसीद मह्यम् दिग्धस्थिभिः कनककुम्भमुखावशिष्टस्वर्वाहिनी विमलचारुजल प्रातर्नमामि जगतां जननीम शेष लोकाधिनाथ गृहिणीमृताब्धिपुत्रीम् कमले कमलाक्षवल्लभे त्वं करुणापूरतरङ्गितैरपाङ्गैः अवलोकय माम किञ्चनाम् प्रथमम् पात्रम् कृत्रिमम् दयायाः स्तुवन्ति ये स्तुतिभिर्मुभिर्वहम् त्रयीम् मयिम् त्रिभुवन् गुणाधिका गुरुतरभाग्यभागिनो भवन्ति ते भुवि जय मा अङ्गं हरेः पुलकभूषणमाश्रयन्ती भृङ्गाङ्गनेव मुकुलाभरणं तमालम् अङ्गीकृता अखिलविभूतिरपाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवतायाः मुग्धा मुहुर्विदधति वदने मुरारेः प्रेमात्रपाप्रणिहितानि गता गतानि मालादृशोर्मधुकरीव सा मे श्रियं दिशतु सागरसम्भवायाः विश्वामरेन्द्रपद विभ्रमदानदक्षा मानन्दहेतुरधिकं मुरुविद्विषोऽपि ईषन्निषीदतु मै क्षणमिक्षणार्ध मिन्दिवरोदर सहोदरमिन्दिरायाः आमीलिताक्षमधिगम्य मुदा मुकुन्द आके करस्थितकनिकपक्ष्मनेत्रं भुत्यै भवेन्मम भुजङ्गशयाङ्गनायाः भावन्तरे मधुजितः श्रितकौस्तुभेयाः रावलीव हरिनीलमयि विभाति कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमावहतु मे कमलालयायाः कालाम्बुदालिलितो रचिकैटभारिर् धाराधरे स्फुरति यातडिदङ्गने वा मातुः समस्त जगतां महनीय मे दिशतु भार्गवनन्दनायाः प्राप्तं पदं प्रथमतः किलि यत्प्रभावान् माङ्गल्यभाजि मधुमाथिनि मन्मथेन मय्यापतेत्तदिह मन्थरमिक्षणार्धम् मन्दालसञ्चमकरालय कन्यकायाः दद्यादयानुपवनोद्रविणाम्बुधारामस्मिन्न किञ्चन विहङ्गशिशौ विशन्ने चिराय दूरं नारायणप्रणयिनी नयनाम्बुवाहः इष्टाविशिष्टमतयोऽपि यया दयार्द्र दृष्ट्या त्रिविष्टपपदं सुलभं लभन्ते दृष्टिः प्रविष्टकमलोदरदीप्तिरिष्टाम् पुष्टिं कृसिष्ठमम पुष्करविष्टरायाः गिर्देवतेति गरुडध्वजसुन्दरीति शाकम्भरीति शशिशेखरवल्लभेति संस्थितायै तस्यै नमः स्त्रिभुवनैकगुरोष्टरुन्यै श्रुत्यै नमोस्तु शुभकर्मफलप्रसुत्यै रत्यै नमोस्तु रमणीयगुणार्डवायै शक्त्यै नमोस्तु शतपत्रनिकेतनायै पुष्ट्यै नमोस्तु पुरुषोत्तमवल्लभायै नमोऽस्तु नालीकनिभाननायै नमोऽस्तु दुग्धोदधिजन्मभुत्यै नमोऽस्तु सोमामृतसोदरायै नमोस्तु नारायणवल्लभायै सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदानविभवानि सरोरुहाक्षि त्वद्वन्दनानि दुरिताहरणोद्यतानि मामेव मातर्णिशं कलयन्तु नान्यत् यत्कटाक्षसमुपासनाविधिः सेवकस्य सकलार्थसम्पदः सन्तनोतिवचनाङ्गमान् सैष्ठां मुरारिहृदयेश्वरीं भजे सरसिजिनिलये सरोजहस्ते धवलतरांशुकगन्धमाल्यशोभे भगवति हरिवल्लभे मनोज्ञेते भुवनभूतिकरी प्रसीद मह्यम् दिग्धस्थिभिः कनककुम्भमुखावशिष्टस्वर्वाहिनी विमलचारुजल प्रातर्नमामि जगतां जननीम शेष लोकाधिनाथ गृहिणीमृताब्धिपुत्रीम् कमले कमलाक्षवल्लभे त्वं त्वम् करुणापूरतरङ्गितैरपाङ्गैः अवलोकय माम किञ्चनाम् प्रथमम् पात्रम् कृत्रिमम् दयायाः स्तुवन्ति ये स्तुतिभिर्मुभिर्वहम् त्रयीम् मयिम् त्रिभुवन् मातरम् रमाम् गुणाधिका गुरुतरभाग्यभागिनो भवन्ति ते भुवि बुध जय मा महालक्ष्मि अङ्गं हरेः पुलकभूषणमाश्रयन्ती भृङ्गाङ्गनेव मुकुलाभरणं तमालम् अङ्गीकृता अखिलविभूतिरपाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवतायाः मुग्धा मुहुर्विदधति वदने मुरारेः प्रेमात्रपाप्रणिहितानि गता गतानि मालादृशोर्मधुकरीव सा मे श्रियं दिशतु सागरसम्भवायाः विश्वामरेन्द्रपद विभ्रमदानदक्षा मानन्दहेतुरधिकं मुरुविद्विषोऽपि ईषन्निषीदतु मै क्षणमिक्षणार्ध मिन्दिवरोदर सहोदरमिन्दिरायाः आमीलिताक्षमधिगम्य मुदा मुकुन्द आके करस्थितकनिकपक्ष्मनेत्रं भुत्यै भवेन्मम भुजङ्गशयाङ्गनायाः भावन्तरे मधुजितः श्रितकौस्तुभेयाः विभाति कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमावहतो मे कमलालयाः कालाम्बुदालिलितो रचिकैटभारेर् धाराधरे स्फुरति यातडिदङ्गने वा मातुः समस्त जगतां महनीय मे दिशतु भार्गवनन्दनायाः प्राप्तं पदं प्रथमतः किलि यत्प्रभावान् माङ्गल्यभाजि मधुमाथिनि मन्मथेन मय्यापतेत्तदिह मन्थरमिक्षणार्धं मन्दालसञ्चमकरालय दद्यादुदयानुपवनोद्रविणाम्बुधारामस्मिन्न किञ्चन विहङ्गशिशौ विशन्ने चिराय दूरं नारायणप्रणयिनी नयनाम्बुवाहः इष्टाविशिष्टमतयोऽपि यया दयार्द्र दृष्ट्या त्रिविष्टपपदं सुलभं लभन्ते दृष्टिः प्रविष्टकमलोदरदीप्तिरिष्टाम् पुष्टिं कृसिष्ठमम पुष्करविष्टरायाः गिर्देवतेति गरुडध्वजसुन्दरीति शाकम्भरीति शशिशेखरवल्लभेति सृष्टिस्थितिप्रलयकेलिसुसंस्थितायै तस्यै नमः स्त्रिभुवनैकगुरोष्टरुन्यै श्रुत्यै नमोस्तु शुभकर्मफलप्रसुत्यै रत्यै नमोस्तु रमणीयगुणार्डवायै शक्त्यै नमोस्तु शतपत्रनिकेतनायै पुष्ट्यै नमोस्तु पुरुषोत्तमवल्लभायै नमोऽस्तु नालीकनिभाननायै नमोऽस्तु दुग्धोदधिजन्मभुत्यै नमोऽस्तु सोमामृतसोदरायै नमोस्तु नारायणवल्लभायै सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदानविभवानि सरोरुहाक्षि त्वद्वन्दनानि दुरिताहरणोद्यतानि मामेव मातर्णिशं कलयन्तु नान्यत् यत्कटाक्षसमुपासनाविधिः सेवकस्य सकलार्थसम्पदः सन्तनोतिवचनाङ्गमान् सैष्ठां मुरारिहृदयेश्वरीं भजे सरसिजनिलये सरोजहस्ते धवलतरांशुकगन्धमाल्यशोभे भगवति हरिवल्लभे मनोज्ञेते भुवनभूतिकरी प्रसीद मह्यं दिग्धस्थिभिः कनककुम्भमुखावशिष्टस्वर्वाहिनी विमलचारुजलप्लुताङ्गिम् प्रातर्नमामि जगतां जननीम शेषलोकाधिनाथ गृहिणीमृताब्धिपुत्रीम् कमले कमलाक्षवल्लभे त्वं त्वम् करुणापूरतरङ्गितैरपाङ्गैः अवलोकय माम किञ्चनाम् प्रथमम् पात्रम् कृत्रिमम् दयायाः स्तुवन्ति ये स्तुतिभिर्मुभिर्वहम् त्रयीम् मयिम् त्रिभुवनमातरम् रमाम् गुणाधिका गुरुतरभाग्यभागिनो भवन्ति ते भुवि बुध जय मा महालक्ष्मि अङ्गं हरेः पुलकभूषणमाश्रयन्ती भृङ्गाङ्गनेव मुकुलाभरणं तमालम् अङ्गीकृता अखिलविभूतिरपाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवतायाः मुग्धा मुहुर्विदधति वदने मुरारेः प्रेमात्रपाप्रणिहितानि गता गतानि मालादृशोर्मधुकरीव सा मे श्रियं दिशतु सागरसम्भवायाः विश्वामरेन्द्रपदविभ्रमदानदक्षा मानन्दहेतुरधिकं मुरुविद्विषोऽपि ईषन्निषीदतु मैक्षणमिक्षणार्ध मिन्दिवरोदर सहोदरमिन्दिरायाः आमीलिताक्षमधिगम्य मुदा मुकुन्द आके करस्थितकनिकपक्ष्मनेत्रं भुत्यै भवेन्मम भुजङ्गशयाङ्गनायाः भावन्तरे मधुजितः श्रितकौस्तुभेयाः रावलीव विभाति कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमावहतु मे कमलालयायाः कालाम्बुदालि ललितो धाराधरे स्फुरति यातडिदङ्गने वा मातुः समस्त जगतां महनीय मे दिशतु भार्गवनन्दनायाः प्राप्तं पदं प्रथमतः किलि यत्प्रभावान् माङ्गल्यभाजि मधुमाथिनि मन्मथेन मय्यापतेत्तदिह मन्थरमिक्षणार्धम् मन्दालसञ्चमकरालय कन्यकायाः दद्यादुदयानुपवनोद्रविणाम्बुधारामस्मिन्न किञ्चन विहङ्गशिशौ विशन्ने चिराय दूरं नारायणप्रणयिनी नयनाम्बुवाहः इष्टाविशिष्टमतयोऽपि यया दयार्द्र दृष्ट्या त्रिविष्टपपदं सुलभं लभन्ते दृष्टिः प्रविष्टकमलोदरदीप्तिरिष्टाम् पुष्टिं कृसिष्ठमम पुष्करविष्टरायाः गिर्देवतेति गरुडध्वजसुन्दरीति शाकम्भरीति शशिशेखरवल्लभेति सृष्टिस्थितिप्रलयकेलिसुसंस्थितायै तस्यै नमः स्त्रिभुवनैकगुरोष्टरुन्यै श्रुत्यै नमोस्तु शुभकर्मफलप्रसुत्यै रत्यै नमोस्तु रमणीयगुणार्डवायै शक्त्यै नमोस्तु शतपत्रनिकेतनायै पुष्ट्यै नमोस्तु पुरुषोत्तमवल्लभायै नमोऽस्तु नालीकनिभाननायै नमोऽस्तु दुग्धोदधिजन्मभुत्यै नमोऽस्तु सोमामृतसोदरायै नमोस्तु, नमोस्तु नारायणवल्लभायै सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदानविभवानि सरोरुहाक्षि त्वद्वन्दनानि दुरिताहरणोद्यतानि मामेव मातर्णिशं कलयन्तु नान्यत् यत्कटाक्षसमुपासनाविधिः सेवकस्य सकलार्थसम्पदः सन्तनोतिवचनाङ्गमान् सैष्ठां मुरारिहृदयेश्वरीं भजे सरसिजिनिलये सरोजहस्ते धवलतरांशुकगन्धमाल्यशोभे भगवति हरिवल्लभे मनोज्ञेते भुवनभूतिकरी प्रसीद मह्यं दिग्धस्थिभिः कनककुम्भमुखावशिष्टस्वर्वाहिनी विमलचारुजलप्लुताङ्गिं प्रातर्नमामि जगतां जननीम शेषलोकाधिनाथ गृहिणीमृताब्धिपुत्रीम् कमले कमलाक्ष वल्लभे त्वम् करुणापूरतरङ्गितैरपाङ्गैः अवलोकय माम किञ्चनाम् प्रथमम् पात्रम् कृत्रिमम् दयायाः स्तुवन्ति ये स्तुतिभिर्मुभिर्वहम् त्रयीम् मयिम् त्रिभुवन् मातरम् रमाम् गुणाधिका गुरुतरभाग्यभागिनो भवन्ति ते भुवि बुध जय मा महालक्ष्मि अङ्गं हरेः पुलकभूषणमाश्रयन्ती भृङ्गाङ्गनेव मुकुलाभरणं तमालम् अङ्गीकृता अखिलविभूतिरपाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवतायाः मुग्धा मुहुर्विदधति वदने मुरारेः प्रेमात्रपाप्रणिहितानि गता गतानि मालादृशोर्मधुकरीव सा मे श्रियं दिशतु सागरसम्भवायाः विश्वामरेन्द्रपदविभ्रमदानदक्षा मानन्दहेतुरधिकं मुरुविद्विषोऽपि ईषन्निषीदतु मैक्षणमिक्षणार्ध मिन्दिवरोदर सहोदरमिन्दिरायाः आमीलिताक्षमधिगम्य मुदा मुकुन्द आके करस्थितकनिकपक्ष्मनेत्रम्भुत्यै भवेन्मम भुजङ्गशयाङ्गनायाः भावन्तरे मधुजितः श्रितकौस्तुभेयाः विभाति कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमावहतो मे कमलालयायाः कालाम्बुदालि ललितो धाराधरे स्फुरति यातडिदङ्गने वा मातुः समस्त जगतां महनीय भद्राणि मे दिशतु भार्गवनन्दनायाः प्राप्तं पदं प्रथमतः किलि यत्प्रभावान् माङ्गल्यभाजि मधुमाथिनि मन्मथेन मय्यापतेत्तदिह मन्थरमिक्षणार्धं मन्दालसञ्चमकरालय कन्यकायाः दद्यादुदयानुपवनोद्रविणाम्बुधारामस्मिन्न किञ्चन विहङ्गशिशौ विशन्ने चिराय दूरं नारायणप्रणयिनी नयनाम्बुवाहः इष्टाविशिष्टमतयोऽपि यया दयार्द्र दृष्ट्या त्रिविष्टपपदं सुलभं लभन्ते दृष्टिः प्रविष्टकमलोदरदीप्तिरिष्टाम् पुष्टिं कृसिष्ठमम पुष्करविष्टरायाः गिर्देवतेति गरुडध्वजसुन्दरीति शाकम्भरीति शशिशेखरवल्लभेति संस्थितायै तस्यै नमः स्त्रिभुवनैकगुरोष्टरुन्यै श्रुत्यै नमोस्तु शुभकर्मफलप्रसुत्यै रत्यै नमोस्तु रमणीयगुणार्डवायै शक्त्यै नमोस्तु शतपत्रनिकेतनायै पुष्ट्यै नमोस्तु पुरुषोत्तमवल्लभायै नमोऽस्तु नालीकनिभाननायै नमोऽस्तु दुग्धोदधिजन्मभुत्यै नमोऽस्तु सोमामृतसोदरायै नमोस्तु, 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 नमोस्तु नारायणवल्लभायै सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदानविभवानि सरोरुहाक्षि त्वद्वन्दनानि दुरिताहरणोद्यतानि मामेव मातर्णिशं कलयन्तु नान्यत् यत्कटाक्षसमुपासनाविधिः सेवकस्य सकलार्थसम्पदः सन्तनोतिवचनाङ्गमान् सैष्ठां मुरारिहृदयेश्वरीं भजे सरसिजिनिलये सरोजहस्ते धवलतरांशुकगन्धमाल्यशोभे भगवति हरिवल्लभे मनोज्ञेति भुवनभूतिकरी प्रसीद मह्यं दिग्धस्थिभिः कनककुम्भमुखावशिष्टस्वर्वाहिनी विमलचारुजलप्लुताङ्गिं प्रातर्नमामि जगतां जननीम शेषलोकाधिनाथ गृहिणीमृताब्धिपुत्रीम् कमले कमलाक्षवल्लभे त्वम् करुणापूरतरङ्गितैरपाङ्गैः अवलोकय माम किञ्चनाम् प्रथमम् पात्रम् कृत्रिमम् दयायाः स्तुवन्ति ये स्तुतिभिर्मुभिर्वहम् त्रयीम् मयिम् त्रिभुवन् गुणाधिका गुरुतरभाग्यभागिनो भवन्ति ते भुवि जय मा अङ्गं हरेः पुलकभूषणमाश्रयन्ती भृङ्गाङ्गनेव मुकुलाभरणं तमालम् अङ्गीकृता अखिलविभूतिरपाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवतायाः मुग्धा मुहुर्विदधति वदने मुरारेः प्रेमात्रपाप्रणिहितानि गता गतानि मालादृशोर्मधुकरीव सा मे श्रियं दिशतु सागरसम्भवायाः विश्वामरेन्द्रपद विभ्रमदानदक्षा मानन्दहेतुरधिकं मुरुविद्विषोऽपि ईषन्निषीदतु मै क्षणमिक्षणार्ध मिन्दिवरोदर सहोदरमिन्दिरायाः आमीलिताक्षमधिगम्य मुदा मुकुन्द मानन्दकन्दमनिमेषमनङ्गतन्त्रम् आके करस्थितकनिकपक्ष्मनेत्रं भुत्यै भवेन्मम भुजङ्गशयाङ्गनायाः भावन्तरे मधुजितः श्रितकौस्तुभेयाः रावलीव विभाति कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमावहतु मे कमलालयायाः कालाम्बुदालि ललितो रचिकैटभारिर् धाराधरे स्फुरति या मातुः समस्त जगतां महनीय भद्राणि मे दिशतु भार्गवनन्दनायाः प्राप्तं पदं प्रथमतः किलि यत्प्रभावान् माङ्गल्यभाजिमधुमाथिनिमन्मथेन मय्यापतेत्तदिह मन्थरमिक्षणार्धं मन्दालसञ्चमकरालय कन्यकायाः दद्यादयानुपवनोद्रविणाम्बुधारामस्मिन्न किञ्चन विहङ्गशिशौ विशन्ने चिराय दूरं नारायणप्रणयिनी नयनाम्बुवाहः इष्टाविशिष्टमतयोऽपि यया दयार्द्र दृष्ट्या त्रिविष्टपपदं सुलभं लभन्ते दृष्टिः प्रविष्टकमलोदरदीप्तिरिष्टाम् पुष्टिं कृसिष्ठमम पुष्करविष्टरायाः गिर्देवतेति गरुडध्वजसुन्दरीति शाकम्भरीति शशिशेखरवल्लभेति संस्थितायै तस्यै नमः स्त्रिभुवनैकगुरोष्टरुन्यै श्रुत्यै नमोस्तु शुभकर्मफलप्रसुत्यै रत्यै नमोस्तु रमणीयगुणार्डवायै शक्त्यै नमोस्तु शतपत्रनिकेतनायै पुष्ट्यै नमोस्तु पुरुषोत्तमवल्लभायै नमोऽस्तु नालीकनिभाननायै नमोऽस्तु दुग्धोदधिजन्मभुत्यै नमोऽस्तु सोमामृतसोदरायै नमोस्तु नारायणवल्लभायै सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदानविभवानि सरोरुहाक्षि त्वद्वन्दनानि दुरिताहरणोद्यतानि मामेव मातर्णिशं कलयन्तु नान्यत् यत्कटाक्षसमुपासनाविधिः सेवकस्य सकलार्थसम्पदः सन्तनोतिवचनाङ्गमान् सैष्ठां मुरारिहृदयेश्वरीं भजे सरसिजिनिलये सरोजहस्ते धवलतरांशुकगन्धमाल्यशोभे भगवति हरिवल्लभे मनोज्ञेति भुवनभूतिकरी प्रसीद मह्यं दिग्धस्थिभिः कनककुम्भमुखावशिष्टस्वर्वाहिनी विमलचारुजलप्लुताङ्गिं प्रातर्नमामि जगतां जननीम शेषलोकाधिनाथ गृहिणीमृताब्धिपुत्रीम् कमले कमलाक्ष त्वं त्वम् करुणापूरतरङ्गितैरपाङ्गैः अवलोकय माम किञ्चनाम् प्रथमम् पात्रम् कृत्रिमम् दयायाः स्तुवन्ति ये स्तुतिभिर्मुभिर्वहम् त्रयीम् मयिम् त्रिभुवन् गुणाधिका गुरुतरभाग्यभागिनो भवन्ति ते भुवि जय मा अङ्गं हरेह पुलकभूषणमाश्रयन्ती भृङ्गाङ्गनेव मुकुलाभरणं तमालम् अङ्गीकृता अखिलविभूतिरपाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवतायाः मुग्धा मुहुर्विदधति वदने मुरारेः प्रेमात्रपाप्रणिहितानि गता गतानि मालादृशोर्मधुकरीव सा मे श्रियं दिशतु सागरसम्भवायाः विश्वामरेन्द्रपद विभ्रमदानदक्षा मानन्दहेतुरधिकं मुरुविद्विषोऽपि ईषन्निषीदतु मै क्षणमिक्षणार्ध मिन्दिवरोदर सहोदरमिन्दिरायाः आमीलिताक्षमधिगम्य मुदा मुकुन्द आके करस्थितकनिकपक्ष्मनेत्रं भुत्यै भवेन्मम भुजङ्गशयाङ्गनायाः भावन्तरे मधुजितः श्रितकौस्तुभेयाः विभाति कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमावहतो मे कमलालयायाः कालाम्बुदालि ललितो रचिकैटभारिर् धाराधरे स्फुरति या तडिदङ्गने मातुः समस्त जगतां महनीय भद्राणि मे दिशतु भार्गवनन्दनायाः प्राप्तं पदं प्रथमतः किलि यत्प्रभावान् माङ्गल्यभाजिमधुमाथिनि मन्मथेन मय्यापतेत्तदिह मन्थरमिक्षणार्धं मन्दालसञ्चमकरालय कन्यकायाः दद्यादिदयानुपवनोद्रविणाम्बुधारामस्मिन्न किञ्चन विहङ्गशिशौ विशन्ने चिराय दूरं नारायणप्रणयिनी नयनाम्बुवाहः इष्टाविशिष्टमतयोऽपि यया दयार्द्र दृष्ट्या त्रिविष्टपपदं सुलभं लभन्ते दृष्टिः प्रविष्टकमलोदरदीप्तिरिष्टाम् पुष्टिं कृसिष्ठमम पुष्करविष्टरायाः गिर्देवतेति गरुडध्वजसुन्दरीति शाकम्भरीति शशिशेखरवल्लभेति संस्थितायै तस्यै नमः स्त्रिभुवनैकगुरोष्टरुन्यै श्रुत्यै नमोस्तु शुभकर्मफलप्रसुत्यै रत्यै नमोस्तु रमणीयगुणार्डवायै शक्त्यै नमोस्तु शतपत्रनिकेतनायै पुष्ट्यै नमोस्तु पुरुषोत्तमवल्लभायै नमोऽस्तु नालीकनिभाननायै नमोऽस्तु दुग्धोदधिजन्मभुत्यै नमोऽस्तु सोमामृतसोदरायै नमोस्तु नारायणवल्लभायै सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदानविभवानि सरोरुहाक्षि त्वद्वन्दनानि दुरिताहरणोद्यतानि मामेव मातर्णिशं कलयन्तु नान्यत् यत्कटाक्षसमुपासनाविधिः सेवकस्य सकलार्थसम्पदः सन्तनोतिवचनाङ्गमान् सैष्ठां मुरारिहृदयेश्वरीं भजे सरसिजिनिलये सरोजहस्ते धवलतरांशुकगन्धमाल्यशोभे भगवति हरिवल्लभे मनोज्ञेते भुवनभूतिकरी प्रसीद मह्यं दिग्धस्थिभिः कनककुम्भमुखावशिष्टस्वर्वाहिनी विमलचारुजलप्लुताङ्गिं प्रातर्नमामि जगतां जननीम शेषलोकाधिनाथ गृहिणीमृताब्धिपुत्रीम् कमले कमलाक्षवल्लभे त्वं त्वम् करुणापूरतरङ्गितैरपाङ्गैः अवलोकय माम किञ्चनाम् प्रथमम् पात्रम् कृत्रिमम् दयायाः स्तुवन्ति ये स्तुतिभिर्मुभिर्वहम् त्रयीम् मयिम् त्रिभुवन् गुणाधिका गुरुतरभाग्यभागिनो भवन्ति ते भुवि जय मा अङ्गं हरेः पुलकभूषणमाश्रयन्ती भृङ्गाङ्गनेव मुकुलाभरणं तमालम् अङ्गीकृता अखिलविभूतिरपाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवतायाः मुग्धा मुहुर्विदधति वदने मुरारेः प्रेमात्रपाप्रणिहितानि गता गतानि मालादृशोर्मधुकरीव सा मे श्रियं दिशतु सागरसम्भवायाः विश्वामरेन्द्रपद विभ्रमदानदक्षा मानन्दहेतुरधिकं मुरुविद्विषोऽपि ईषन्निषीदतु मै क्षणमिक्षणार्ध मिन्दिवरोदर सहोदरमिन्दिरायाः आमीलिताक्षमधिगम्य मुदा मुकुन्द आके करस्थितकनिकपक्ष्मनेत्रं भुत्यै भवेन्मम भुजङ्गशयाङ्गनायाः भावन्तरे मधुजितः श्रितकौस्तुभेयाः विभाति कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमावहतो मे कमलालयाः कालाम्बुदालिलितो रचिकैटभारिर् धाराधरे स्फुरति या तडिदङ्गने मातुः समस्त जगतां महनीय भद्राणि मे दिशतु भार्गवनन्दनायाः प्राप्तं पदं प्रथमतः किलि यत्प्रभावान् माङ्गल्यभाजिमधुमाथिनि मन्मथेन मय्यापतेत्तदिह मन्थरमिक्षणार्धं मन्दालसञ्चमकरालय कन्यकायाः दद्यादयानुपवनोद्रविणाम्बुधारामस्मिन्न किञ्चन विहङ्गशिशौ विशन्ने चिराय दूरं नारायणप्रणयिनी नयनाम्बुवाहः इष्टाविशिष्टमतयोऽपि यया दयार्द्र दृष्ट्या त्रिविष्टपपदं सुलभं लभन्ते दृष्टिः प्रविष्टकमलोदरदीप्तिरिष्टाम् पुष्टिं कृसिष्ठमम पुष्करविष्टरायाः गिर्देवतेति गरुडध्वजसुन्दरीति शाकम्भरीति शशिशेखरवल्लभेति संस्थितायै तस्यै नमः स्त्रिभुवनैकगुरोष्टरुन्यै श्रुत्यै नमोस्तु शुभकर्मफलप्रसुत्यै रत्यै नमोस्तु रमणीयगुणार्डवायै शक्त्यै नमोस्तु शतपत्रनिकेतनायै पुष्ट्यै नमोस्तु पुरुषोत्तमवल्लभायै नमोऽस्तु नालीकनिभाननायै नमोऽस्तु दुग्धोदधिजन्मभुत्यै नमोऽस्तु सोमामृतसोदरायै नमोस्तु नारायणवल्लभायै सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदानविभवानि सरोरुहाक्षि त्वत् वन्दनानि दुरिताहरणोद्यतानि मामेव मातर्णिशं कलयन्तु नान्यत् यत्कटाक्षसमुपासनाविधिः सेवकस्य सकलार्थसम्पदः सन्तनोतिवचनाङ्गमानि सैष्ठवां मुरारिहृदयेश्वरीं भजे सरसिजिनिलये सरोजहस्ते धवलतरांशुकगन्धमाल्यशोभे भगवति हरिवल्लभे मनोज्ञेते भुवनभूतिकरी प्रसीद मह्यम् दिग्धस्थिभिः कनककुम्भमुखावशिष्टस्वर्वाहिनी विमलचारुजल प्रातर्नमामि जगतां जननीम शेष लोकाधिनाथ गृहिणीमृताब्धिपुत्रीम् कमले कमलाक्षवल्लभे त्वं करुणापूरतरङ्गितैरपाङ्गैः अवलोकय माम किञ्चनाम् प्रथमम् पात्रम् कृत्रिमम् दयायाः स्तुवन्ति ये स्तुतिभिर्मुभिर्वहं त्रयीं मयि त्रिभुवन् मातरं रमां गुणाधिका गुरुतरभाग्यभागिनो भवन्ति ते भुवि बुधभाविताश्रयाः जय मा महालक्ष्मि अङ्गं हरेः पुलकभूषणमाश्रयन्ती भृङ्गाङ्गनेव मुकुलाभरणं तमालम् अङ्गीकृता अखिलविभूतिरपाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवतायाः मुग्धा मुहुर्विदधति वदने मुरारेः प्रेमात्रपाप्रणिहितानि गता गतानि मालादृशोर्मधुकरीव सा मे श्रियं दिशतु सागरसम्भवायाः विश्वामरेन्द्रपद विभ्रमदानदक्षा मानन्दहेतुरधिकं मुरुविद्विषोऽपि ईषन्निषीदतु मै क्षणमिक्षणार्ध मिन्दिवरोदर सहोदरमिन्दिरायाः आमीलिताक्षमधिगम्य मुदा मुकुन्द मानन्दकन्दमनिमेषमनङ्गतन्त्रम् आके करस्थितकनिकपक्ष्मनेत्रं भुत्यै भवेन्मम भुजङ्गशयाङ्गनायाः भावन्तरे मधुजितः श्रितकौस्तुभेयाः रावलीव हरिनीलमयि विभाति कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमावहतु मे कमलालयाः कालाम्बुदालिलितो रचिकैटभारिर् धाराधरे स्फुरति यातडिदङ्गने वा मातुः समस्त जगतां महनीय मे दिशतु भार्गवनन्दनायाः प्राप्तं पदं प्रथमतः किलि यत्प्रभावान् माङ्गल्यभाजि मधुमाथिनि मन्मथेन मय्यापतेत्तदिह मन्थरमिक्षणार्धम् मन्दालसञ्चमकरालय कन्यकायाः दद्यादयानुपवनोद्रविणाम्बुधारामस्मिन्न किञ्चन विहङ्गशिशौ विशन्ने चिराय दूरं नारायणप्रणयिनी नयनाम्बुवाहः इष्टाविशिष्टमतयोऽपि यया दयार्द्र दृष्ट्या त्रिविष्टपपदं सुलभं लभन्ते दृष्टिः प्रविष्टकमलोदरदीप्तिरिष्टाम् पुष्टिं कृसिष्ठमम पुष्करविष्टरायाः गिर्देवतेति गरुडध्वजसुन्दरीति शाकम्भरीति शशिशेखरवल्लभेति संस्थितायै तस्यै नमः स्त्रिभुवनैकगुरोष्टरुन्यै श्रुत्यै नमोस्तु शुभकर्मफलप्रसुत्यै रत्यै नमोस्तु रमणीयगुणार्डवायै शक्त्यै नमोस्तु शतपत्रनिकेतनायै पुष्ट्यै नमोस्तु पुरुषोत्तमवल्लभायै नमोऽस्तु नालीकनिभाननायै नमोऽस्तु दुग्धोदधिजन्मभुत्यै नमोऽस्तु सोमामृतसोदरायै नमोस्तु नारायणवल्लभायै सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदानविभवानि सरोरुहाक्षि त्वद्वन्दनानि दुरिताहरणोद्यतानि मामेव मातर्णिशं कलयन्तु नान्यत् यत्कटाक्षसमुपासनाविधिः सेवकस्य सकलार्थसम्पदः सन्तनोतिवचनाङ्गमान् सैष्ठां मुरारिहृदयेश्वरीं भजे सरसिजिनिलये सरोजहस्ते धवलतरांशुकगन्धमाल्यशोभे भगवति हरिवल्लभे मनोज्ञेते भुवनभूतिकरी प्रसीद मह्यम् दिग्धस्थिभिः कनककुम्भमुखावशिष्टस्वर्वाहिनी विमलचारुजल प्रातर्नमामि जगतां जननीम शेष लोकाधिनाथ गृहिणीमृताब्धिपुत्रीम् कमले कमलाक्षवल्लभे त्वं त्वम् करुणापूरतरङ्गितैरपाङ्गैः अवलोकय माम किञ्चनाम् प्रथमम् पात्रम् कृत्रिमम् दयायाः स्तुवन्ति ये स्तुतिभिर्मुभिर्वहम् त्रयीम् मयिम् त्रिभुवन् मातरम् रमाम् गुणाधिका गुरुतरभाग्यभागिनो भवन्ति ते भुवि बुध जय मा महालक्ष्मि अङ्गं हरेः पुलकभूषणमाश्रयन्ती भृङ्गाङ्गनेव मुकुलाभरणं तमालम् अङ्गीकृता अखिलविभूतिरपाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवतायाः मुग्धा मुहुर्विदधति वदने मुरारेः प्रेमात्रपाप्रणिहितानि गता गतानि मालादृशोर्मधुकरीव सा मे श्रियं दिशतु सागरसम्भवायाः विश्वामरेन्द्रपद विभ्रमदानदक्षा मानन्दहेतुरधिकं मुरुविद्विषोऽपि ईषन्निषीदतु मै क्षणमिक्षणार्ध मिन्दिवरोदर सहोदरमिन्दिरायाः आमीलिताक्षमधिगम्य मुदा मुकुन्द मानन्दकन्दमनिमेषमनङ्गतन्त्रम् आके करस्थितकनिकपक्ष्मनेत्रं भुत्यै भवेन्मम भुजङ्गशयाङ्गनायाः भावन्तरे मधुजितः श्रितकौस्तुभेयाः रावलीव हरिनीलमयि विभाति कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमावहतु मे कमलालयाः कालाम्बुदालिलितो रचिकैटभारेर् धाराधरे स्फुरति यातडिदङ्गने वा मातुः समस्त जगतां महनीय मे दिशतु भार्गवनन्दनायाः प्राप्तं पदं प्रथमतः किलि यत्प्रभावान् माङ्गल्यभाजि मधुमाथिनि मन्मथेन मय्यापतेत्तदिह मन्थरमिक्षणार्धम् मन्दालसञ्चमकरालय कन्यकायाः दद्यादुदयानुपवनोद्रविणाम्बुधारामस्मिन्न किञ्चन विहङ्गशिशौ विशन्ने चिराय दूरं नारायणप्रणयिनी नयनाम्बुवाहः इष्टाविशिष्टमतयोऽपि यया दयार्द्र दृष्ट्या त्रिविष्टपपदं सुलभं लभन्ते दृष्टिः प्रविष्टकमलोदरदीप्तिरिष्टाम् पुष्टिं कृसिष्ठमम पुष्करविष्टरायाः गिर्देवतेति गरुडध्वजसुन्दरीति शाकम्भरीति शशिशेखरवल्लभेति संस्थितायै तस्यै नमः स्त्रिभुवनैकगुरोष्टरुन्यै श्रुत्यै नमोस्तु शुभकर्मफलप्रसुत्यै रत्यै नमोस्तु रमणीयगुणार्डवायै शक्त्यै नमोस्तु शतपत्रनिकेतनायै पुष्ट्यै नमोस्तु पुरुषोत्तमवल्लभायै नमोऽस्तु नालीकनिभाननायै नमोऽस्तु दुग्धोदधिजन्मभुत्यै नमोऽस्तु सोमामृतसोदरायै नमोस्तु, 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 नमोस्तु नारायणवल्लभायै सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदानविभवानि सरोरुहाक्षि त्वद्वन्दनानि दुरिताहरणोद्यतानि मामेव मातर्णिशं कलयन्तु नान्यत् यत्कटाक्षसमुपासनाविधिः सेवकस्य सकलार्थसम्पदः सन्तनोतिवचनाङ्गमान् सैष्ठां मुरारिहृदयेश्वरीं भजे सरसिजिनिलये सरोजहस्ते धवलतरांशुकगन्धमाल्यशोभे भगवति हरिवल्लभे मनोज्ञेते भुवनभूतिकरी प्रसीद मह्यम् दिग्धस्थिभिः कनककुम्भमुखावशिष्टस्वर्वाहिनी विमलचारुजल प्रातर्नमामि जगतां जननीम शेष लोकाधिनाथ गृहिणीमृताब्धिपुत्रीम् कमले कमलाक्षवल्लभे त्वं करुणापूरतरङ्गितैरपाङ्गैः अवलोकय माम प्रथमं पात्रं कृत्रिमं कृत्रिमम् दयायाः स्तुवन्ति ये स्तुतिभिर्मुभिर्वहम् त्रयीम् मयिम् त्रिभुवन् गुणाधिका गुरुतरभाग्यभागिनो भवन्ति ते भुवि जय मा